सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषामुपगत विनयां द्योतमानार्थरेखां कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषामुपगत विनयां द्योतमानार्थरेखां कल्याणीं देवगौरी प्रिय मम कविता कन्यकां त्वं गृहाण।